We are closing our Kuchipudi dance recital with a hymn in praise of Ma Durga. In this, we are going to depict the story of slaying Demon King Mahishasura, set to Ragamalika, Aigiri Nandini. माहेश्वरी महाकाली पाहि सृष्टिलयङ्करी माहेश्वरी महाकाली पाहि सृष्टिलयङ्करी माहेश्वरी महाकाली पाहि सृष्टिलयङ्करी आदिशक्ति पालरात्रि
विष्णुमायेति सप्तिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै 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 नमो नमः नमस्तस्यै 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 नमो नमः ॐ शान्ति शान्ति शान्तिः That was a breathtaking performance from Madhvi Malayan team, Mekhala, Yashashwini, Dhatri and Shruti.